గోవింద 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 सेन्द्र सोक्षर परमस्वराट ओम तद्वायु ओम तदात्मा ओम तत्सत्यम ओम तत्सर्वं तत्पुरो नमः अंतर्बहिश्च भूतेषु गृहायां विश्वमूर्तिषु त्वं यज्ञस्थं वचत्कारस्त्वं इंद्रस्तरुद्रोज्योतिरसमृतं ब्रह्मभूर्भवस्वरं राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणा नो दुर्गो प्रचोदयात् तत्पुरुषाय धीमहि वक्रतुण्डाय धीमहि तन्नो दन्तसेनाय धीमहि तन्नः षण्मुख प्रचोदयात् नारायणाय विद्महे वासुदेवाय आत्मजं वानरयूथं मुख्यं श्रीरामदूतं शिरसा नमामि आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तिरुगो यानि कानि च पापानि जन्मान्तర तिरगंडे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिण पदे पदे पापोऽहं पापकर्माहं पापात्मा पापशम्भोत्राहि मां कृपया देव शरणागतवत्सला अन्यदा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन చెప్పుకోండి రక్ష రక్ష శ్రీదేవి గోవింద గోవింద